सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं
श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्वने वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं
हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्ध्वनि वसन्तम् आनन्दकन्दं हत्पाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपाप्यवृन्दं वाराणसीनाथमन्नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये।